हलो महोदय, नमस्ते नमस्ते। अस्तु अस्तु। इदानीं संस्कृतछात्रेभ्यः अवसराः सन्ति वा? आं महोदय, आम् आम् आं महोदय नमस्ते। इदानीं किम् अस्ति, संस्कृते JCO इति एकं मिलिटरि आर्मि मध्ये JCO इति अस्ति। तत्र यः संस्कृतं MA पठितवान्, यः BA कर्मकाण्डं पठितवान्, तस्य कृते अवसरः अस्ति। तत्र प्रतिवर्षं 75 अधिकपदानि आगच्छन्ति। धर्मगुरु इति पोस्ट् अस्ति। पुनः तत्र एकम् एतद् ब्याङ्किङ्ग् मध्ये राजभाषा सेल् इति अस्ति। तत्रापि अवसराः वर्तन्ते। तत्र संस्कृत MA उत्तीर्णः अथवा आचार्य उत्तीर्णानां कृते एतद् पदानि भवन्ति। पुनः अस्माकं केरळे 2000 पाठशालाः महाविद्यालयाः सन्ति। ये एतद् परन्तु संस्कृतमहाविद्यालयानां संख्या न्यूना अस्ति। तत्र ये रिटैर्मेण्ट् भवन्ति, ये निवृत्ताः भवन्ति, तेषां स्थानेषु अपि भवति। पुनः नूतनमहाविद्यालयाः आगच्छन्ति, तत्रापि एतद् नियुक्तिः भवति। अतः इदानीं राष्ट्रीयसंस्कृतसंस्थाने अपि बहूनि पदानि आगतानि सन्ति। अतः तावदेव नास्ति, प्रोजेक्ट् इत्यादिषु अपि भवितुं शक्यते। एवं संस्कृते अतीव व्यापकतया पदानि इत्यादि आगच्छन्ति, परन्तु पठितुं छात्राः एव आगच्छन्तु, पठन्तु। उत्तमम् उत्तमम्।